हिरण्याक्षं तावद्वरद भवदन्वेषणपरम् चरन्तं साम्भर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुदे नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तवबलम् समायावी विष्णुर्हरति भवदीयां वसुमतिम् प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथो भवन्तं सम्प्रापद्धरणि धरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरोक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंश्र शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तां मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकोत्सुक्यान् मिलति सुरसङ्गे द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोर्मध्ये तस्मिंस्तव खलु गदायां दितिभुवो गदाघातात् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलं काल प्रतिमरुषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलव निपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नन्तमसुरम् कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्रात् दपतदृशिभिश्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदया मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नद्वरतनुम् त्वचि छन्दो रोमस्वपि उषगणश्चक्षुषि घृतम् चतुर्भूतारोङ्ग्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवन मुखरैर्मोदितमनः महीयस्य मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्टं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते हिरण्याक्षं तावद्वरद भवदन्वेषणपरम्